अधिकरणता बोध्यते तत्र नूनम अधिकरणता आधेयता निरूपितैव भवति। धन्यवाद। यत्र अधिकरणता तर्हि स्थान शब्दे यदि अधिकरणे अर्थे ल्युट् प्रत्ययः अंगीक्रियते चेत् अधिकरणता यत्किंचित् निष्ठाधेयता निरूपितैव स्यात् खलु। तर्हि अधिकरणता कुत्र अस्ति? ईकारे उकारे च अधिकरणता। किन्निष्ठाधिकरणता निरूपिता किन्निष्ठाधेयता निरूपिता अधिकरणता अत्र विवक्षिता? यंग वंग अर्थात अत्र यंग वर्तते तस्य अधिकरणमस्ति ईकारः, वंग अस्ति तस्य अधिकरणं वर्तते उकारः। तर्हि अधिकरणता किन्निरूपिता जाता? अधिकरणता यंग वंग निष्ठ आधेयता निरूपिता अधिकरणता जाता एवं खलु। तर्हि स्थान शब्दे यदि अधिकरण अर्थे ल्युट् प्रत्ययः अंगीक्रियते चेत् यंग वंग स्थानौ इत्यस्य अर्थः भवति यंग वंग निष्ठ आधेयता निरूपित अधिकरणताश्रयतया यौ ईदूतौ दृष्टौ तयोः नदि संज्ञा न भवति इति सूत्रार्थः। अर्थात क्वचित् एकत्र यङादेशः यदा जातः भवेत् तदा यंग निष्ठाधेयता निरूपिता अधिकरणता ईकारे अस्ति इति वक्तुं शक्यते। यथा सिद्धांत कौमुद्यां श्री शब्दस्य नदि संज्ञायाः निषेधार्थम् इदं सूत्रं प्रवृत्तं वर्तते। तर्हि इदानीं श्री आम इति स्थिते श्रीणाम इति भवति खलु। श्री आम इति स्थिते श्रीणाम इति रूपं भवति। श्री शब्दस्य अन्यत्र नदि संज्ञा न भवति खलु। अतएव संबोधने अम्बार्थ नद्योर हरस्व इति सूत्रेण हरस्वं न भवति अपितु हे श्रीः इत्येव रूपं संबोधने। अत्र श्री शब्दावयव ईकारस्य नदि संज्ञायाः निषेधः ने यंग वंग स्थानावस्त्री इति सूत्रेण भवति। तर्हि यंग निष्ठ आधेयता निरूपिताधिकरणता क्वचित् ईकारे यदि प्रसिद्ध दृष्टा स्यात् तदा नदि संज्ञायाः निषेधः। तर्हि द्विवचने प्रथमा द्विवचने श्री औ अत्र रूपं किं भवति? श्रियौ। तर्हि श्री शब्दावयव ईकारस्य स्थाने यङादेशः जातः वर्तते न वा? तर्हि यङादेशनिष्ठ स्थान यङ आधेयता निरूपिताधिकरणताश्रयतया ईकारः प्रसिद्धो जातः न वा? तस्य अन्यत्र नदि संज्ञायाः निषेधः क्रियते। सारांशः अयं वर्तते यत् यङादेशस्य स्थानित्वेन प्रसिद्धौ यौ ईदूतौ। यङादेशस्य स्थानित्वेन प्रसिद्धौ यौ ईदूतौ तस्य नदि संज्ञायाः निषेधः। तदेव भट्टोजि दीक्षितैः यत्र यङादेशः निष्पद्येते अर्थात यत्र ईकारस्य उकारस्य ईकारस्य स्थाने यङादेशः निष्पद्यते उकारस्य स्थाने यङादेशः निष्पद्यते तस्य यङादेशनिष्ठ स्थानिता निरूपित आदेशतास्त्र यङादेशनिष्ठाधेयता निरूपित अधिकरणताश्रयस्य ईकारस्य वङादेशनिष्ठाधेयता निरूपित अधिकरणताश्रयस्य उकारस्य नदि संज्ञा न भवति इति सूत्रार्थः। यत्र तु यङादेशः प्राप्तः वर्तते, प्राप्तः इत्युक्ते एवम् अहं स्थापयितुं गच्छामि, अत्र एवम् अहम् एतत् यन्त्रम् अत्र एवम् अहं स्थापयितुं गच्छामि। भट्टः उक्तवान् गुरुजी न तत्र न स्थापयन्तु। तर्हि यदि अहम् अत्र न स्थापितवान् यन्त्रं चेत् अत्र अधिकरणता आगता? केवलं स्थापयितुं गच्छामि स्म किन्तु स्थापयितुं गमनेन अत्र अधिकरणता आगता? नागता। तर्हि यङः प्राप्तिः आसीत्, यङः प्रवृत्तिः न जाता,
चेत ईकारे अधिकरण यंगादेश निष्ठ स्थानिता निरूपित आदेश यंगादेश निष्ठ आधेयता निरूपित अधिकरणता ईकारे आगता नागता तादृश स्थले नदी संज्ञायाः निषेधः न भवति यत्र यंगादेशः केनचित् बाधितः यथा प्रध्यौ प्रध्यः प्रकृष्टाधि प्रधि यस्य न प्रकृष्टाधि प्रधि तौ प्रध्यौ प्रधि औ अत्र यद्यपि यंगादेशः प्राप्तः तथापि स यंगादेशः यणा बाधितः अतः यणा बाधितत्वेन यंगादेश निष्ठाधेयता निरूपिताधिकरणताश्रयः ईकारः न जातः तस्मात् प्रतिघटक ईकारस्य नदी संज्ञायाः निषेधः न भवति एवं खलु अतः यत्र यं वङं निष्पद्येते निष्पद्यते इत्युक्ते भवति तर्हि प्राप्ति यत्र यं वङोः प्राप्तिः अस्ति तत्र न निषेधः नदी संज्ञा न भवति यत्र प्रवृत्तिः भवति तत्रैव नदी संज्ञा प्रवर्तते तर्हि प्राप्ति प्रवृत्त्योर्मध्ये भेदः अवगतः न अवगतः प्राप्तिर्नाम का प्राप्तिर्नाम का बोधयामि प्राप्तिर्नाम लक्ष्ये उद्देश्यतावच्छेदक संबंधः प्राप्ति प्राप्तिर्नाम लक्ष्ये उद्देश्यतावच्छेदक संबंधः प्राप्ति लक्ष्ये विधेय संबंधः प्रवृत्ति लक्ष्ये उद्देश्यतावच्छेदक संबंधः अर्थात यत्र उद्देश्यं वर्तते तत्रैव प्राप्तिः इति वक्तुं शक्यते प्राप्तिः इत्यनेन इदानीं प्रवृत्तिर्न जाता तर्हि सूत्रस्य यद् उद्देश्यतावच्छेदकं तस्य संबंधः वर्तते तर्हि सः संबंधः एव प्राप्तिः इत्युच्यते यथा देव ऐश्वर्यम् इति स्थिते अत्र आद्गुणः इति सूत्रस्य प्राप्तिः अस्ति न वा तर्हि प्राप्तिः इत्युक्ते अवर्ण अवर्णावधिक पूर्व विशिष्ट अवर्णत्वम् अत्र अस्ति अथवा अवर्णावधिक परत्व विशिष्ट अस्त्वम् अत्र वर्तते अस्ति न वा एजब अजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वम् अथवा अवर्णावधिक परत्व विशिष्टम् अस्त्वम् अत्र अस्ति तर्हि उद्देश्यतावच्छेदकं वर्तते अवर्णावधिक परत्व विशिष्ट अस्त्वम् तच्च अस्त्वम् अत्र अस्ति अतः यत्र लक्ष्ये उद्देश्यतावच्छेदक संबंधः तादृश स्थले प्राप्तिः इत्युच्यते यत्र लक्ष्ये विधेय संबंधः तत्र प्रवृत्तिः देवैश्वर्यम् इत्यत्र विधेयायाः वृद्धेः संबंधः घटितत्व संबंधेन घटकत्व संबंधेन वा वर्तते न वा अतः यत्र लक्ष्ये विधेयस्य संबंधः वर्तते तत्र प्रवृत्तिः यत्र लक्ष्ये उद्देश्यतावच्छेदक संबंधः वर्तते सः संबंधः प्राप्तिः तर्हि यत्र यं वङोः प्राप्तिर्वर्तते तावन्मात्रेण नदी संज्ञायाः निषेधः न भवति यादृशस्थले क्वचित् कस्मिंश्चित् एकस्मिन् प्रयोगे यङादेशः जातः स बाधका बाधितः बाधक अबाधितः यङादेशः अभवत् बाधकेन अबाधितः बाधकेन इत्युक्ते अपवाद सूत्रेण अबाधितः यङादेशः जातः तादृशस्य यङादेशस्य स्थानीभूतस्य ईकारस्य नदी संज्ञायाः निषेधः भवति न भवति कः उक्तवान् भवति एवं खलु प्राप्ति वर्तते अपवादेन यङादेशः निवृत्तः चेत् तादृशस्थले न भवति यथा प्रधि
औ इत्यवस्थायाम् अत्र यङादेशस्य प्राप्ति वर्तते, किन्तु यङादेशः एरणे काच संयोगो पूर्वस्य इत्यनेन यङादेशः बाधितः, अतः अत्र यण एव भवति। तर्हि यणाबाधितत्वेन यङादेशनिष्ठ आधेयता निरूपिताधिकरणताश्रयत्वं प्रधिशब्दावयव इकारे नागतम्, अतः प्रधिशब्दावयव इकारस्य नदि संज्ञायाः न निषेधः। अवगतम्? पठन्तु। तिष्ठतो ययोः इति स्थानौ अधिकरणे युटु इयं वङोः स्थानौ इति षष्ठी समासः लेखार्थमाः इयं वङोः स्थितिर्ययोः इति तौ ईदु तौ नदि संज्ञौ न इति सिद्धान्तकम्। यत्र इयं वङौ निष्पद्येते तत्रैव अयं निषेधः। यत्र यं वङौ निष्पद्येते, निष्पद्यते इत्युक्ते आदेशः जातः, निष्पद्यते इत्यस्य कः अर्थः? आदेशः जातः इत्यस्य अर्थः प्रवृत्ति। यं वं निष्ठाधेयता निरूपिताधिकरणताश्रयः यत्र ईकारः, वं निष्ठाधेयता निरूपिताधिकरणताश्रयः यत्र ऊकारः जातः, तादृशस्थले एव नदि संज्ञायाः निषेधः। अत्र अतएव यत्र यं वङौ निष्पद्येते, निष्पद्यते इत्युक्ते यङादेशः जातः, तदा एव यङादेशस्य निष्पत्तिः। वङादेशः जातः कस्मिंश्चित् प्रयोगे, तादृशस्थले एव ईकारस्य उकारस्य नदि संज्ञायाः निषेधः। यथा श्री शब्दात् औ विभक्तौ, श्री औ, अत्र श्री शब्दावयव ईकारस्य स्थाने यङादेशेन श्रियौ इति रूपं, श्रीः श्रियौ भवति खलु। तर्हि श्रीः श्रियौ, श्रियौ इत्यत्र यङादेशनिष्ठाधेयता निरूपिताधिकरणताश्रयत्वम् ईकारे अस्ति। तद तादृश ईकारस्य नदि संज्ञायाः निषेधः। नदि संज्ञायाः निषेधः यदि भवति तर्हि सप्तम्यां ङेरां नद्यां निभ्य इति सूत्रस्य न प्रवृत्तिः, अन्यत्र च आण्नद्याः इति शास्त्रस्य न प्रवृत्तिः, एवञ्च नदि संज्ञा प्रयुक्त कार्याभावः बोधितो भवति। यत्र च न यङादेश यं वङौ न निष्पद्यते, न निष्पद्यते इत्युक्ते यं वं निष्ठाधेयता निरूपिताधिकरणताश्रयौ ईदूतौ न भवतः, तयोः ईकार ऊकारयोः नदि संज्ञायाः निषेधः न भवति। तत्र दृष्टान्तः प्रधि। अवगतम्? यत्र तु अपवादेन बाध्येते तत्र न निषेधः इत्येतदर्थं स्थानग्रहणम्। एतदर्थं सूत्रे स्थानग्रहणं कृतं वर्तते। ने यंग वंग स्थानावस्त्री इति सूत्रे स्थानग्रहणं किमर्थम्? एतद् अर्थबोधनाय। यं वं निष्ठ आधेयता निरूपिताधिकरणता आश्रयत्वं यत्र ईकारे उकारे कस्मिंश्चित् एकस्मिन् प्रयोगे दृष्टं, तादृशस्य अधिकरणताश्रयस्य इकारस्य उकारस्यैव नदि संज्ञायाः निषेधः स्यात्, न अन्यस्य। एवं खलु इति बोधनार्थम् अत्र सूत्रे स्थानग्रहणं कृतं वर्तते। नावगतवती? तर्हि उच्चैः वद, सहर्षं वद। षष्ठी समासे अवधि यदि पंचमी वर्तते, पंचम्याः कः अर्थः? आद्गुणः। बुद्ध्वा प्रश्नं करोतु भो। आद्गुणः इत्यत्र पंचमी अस्ति न वा? तस्याः पंचम्याः कः अर्थः? तर्हि अर्थः अस्ति चेत् न दीयते इत्यस्य कः अभिप्रायः? अर्थः अस्ति चेत् सः यदि शब्दः वर्तते चेत् शब्दजन्यः बोधः, शब्दजन्यः अर्थः शाब्दबोधे भासते एव। तर्हि आत् गुणः, आत् इत्यत्र पंचमी वर्तते, सा पंचमी अवध्यर्थे विहिता वर्तते। आश्रयोरब्धिरुद्देश्यः संबंधः शक्तिरेव वा
यथा यथम विभक्त्यर्था सुपाम कर्मेति भाष्यतः। तर्हि पंचम्याः अवधि अर्थः अस्ति खलु। अतः आद्गुण इत्यस्य अवर्णावधिक परत्व विशिष्ट अच इति उद्देश्यं वर्तते। अतः अथवा ततः यदि आगच्छन्तु चेत् अजव्यवहित पूर्वत्व विशिष्ट अवर्ण आद्गुणहित शास्त्रस्य उद्देश्यम्। उद्देश्यतावच्छेदकम् अजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वम्। उद्देश्य वृत्ति धर्म एव उद्देश्यतावच्छेदक इति कथ्यते। तर्हि अजव्यवहित पूर्वत्व विशिष्टावर्णत्वम् आद्गुणहित शास्त्रीयोद्देश्यतावच्छेदकम् अथवा अवर्णावधिक परत्व विशिष्ट अस्त्वम् आद्गुणहित शास्त्रीयोद्देश्यतावच्छेदकम् उभयथापि वक्तुं शक्यते। अवगतवन्तः? चलो। षष्ठी समासः इति हाँ। इयङादि षष्ठी समासः यङ् वङोः स्थानौ इति यङ् वङ स्थानौ अत्र षष्ठी इति सूत्रेण षष्ठी तत्पुरुष समासः वर्तते। इयङादि स्थित्यधिकरणत्वेन क्वचित् दृष्टौ तदेव अर्थः। यङादि यङादि स्थित्यधिकरणत्वेन दृष्टौ यौ ईदूतौ तयोरेव नदि संज्ञायाः निषेधः न अन्यस्य। तेन हे श्रीः इत्यादौ निषेधसिद्धिः तेन हे श्रीः इत्यादौ निषेधसिद्धिः हे प्रधि इत्यादौ निषेधसिद्धिः न भवति। कुतः? अत्र यं निष्ठ आधेयता निरूपिताधिकरणताश्रयत्वेन श्री शब्दावयव इकारः प्रथमा द्विवचने दृष्टः। अतः श्री शब्दावयव इकारस्य अन्यत्र संबोधने नदि संज्ञायाः निषेधः भवति। प्रधिशब्दे तु प्रधिशब्दावयव इकारस्य यङ्निष्ठा आधेयता निरूपिताधिकरणताश्रयत्वेन क्वचिदपि स्थितिः न दृष्टा वर्तते। तस्मात् संबोधने प्रधिशब्दावयव इकारस्य नति संज्ञायाः न निषेधः। तेन अम्बार्थनद्योर् हरस्वः इति सूत्रेण हरस्वादेशः भवति हे प्रधि। किन्तु श्री शब्दावयव इकारस्य तु नदि संज्ञायाः निषेधः वर्तते इति कृत्वा अम्बार्थनद्योर् हरस्वः इति सूत्रेण अत्र हरस्वादेशः न भवति। नदीत्व निमित्तकः हरस्वादेशो न भवति। नदि संज्ञा निषिद्धा वर्तते। वामि आमि विकल्पेन यङादेशः। स्त्री शब्दस्य आमि विकल्पेन यङादेशः इति सिद्धान्तकौमुद्याम् अर्थः। नदी संज्ञा एवं आम विभक्तौ परतः विकल्पेन नदी संज्ञा विधीयते। अत्र यद्यपि वामि इति सूत्रेण अत्र प्रकृत निषेधस्य प्रकृति इत्युक्ते ने यङ् वङ् स्थानावस्त्री इति प्रकृत निषेधस्य विकल्पः भवति इति प्राचीनाः वदन्ति। तथापि निषेधस्य विकल्पे विधि विकल्प एव फलितः। निषेधस्य निषेधः इत्युक्ते विधिः। यथा नैयायिकैः अत्यन्ता भावाभावः प्रतियोगी स्वरूपः, घटात्यन्ता भावाभावः घटस्वरूपः, तद्वदेव निषेधस्य निषेधः। निषेधः इत्युक्ते यस्य कस्यचित् निषेधः भवति निषेध्योऽपि सः भवति खलु। तर्हि निषेधस्य निषेधः इत्युक्ते नदी संज्ञायाः निषेधः, तस्य आमि प्रत्यये परतः निषेधः। तर्हि नदी संज्ञायाः निषेधः भवति चेत् निषेध्य नदी संज्ञा वर्तते। तर्हि नदी संज्ञा अभाव अभाव इत्युक्ते नदी संज्ञा। तर्हि निषेधस्य निषेधे बोधिते प्रतियोगिनः सत्वं बोधितं भवति। निषेध इत्युक्ते अभावः, अभावस्य अभावः यदा बोध्यते तदा प्रतियोगिनः सत्वं भवति। तर्हि अत्र नदी संज्ञायाः निषेधः ने यङ् वङ् स्थानावस्त्री
इति सूत्रेण नदी संज्ञायाः निषेधः कृतः, तस्य निषेधस्य निषेधः वामी इति सूत्रेण कृतः चेत् विधि विकल्पः अर्थात् नदी संज्ञायाः विकल्पत्वं समागतं, तेन वामी नदी संज्ञा विकल्पेन भवति, वामी नदी संज्ञा विकल्पेन भवति इति फलितार्थ कथनं वर्तते। अतएव मया भट्टोजि दीक्षितेन सिद्धांत कौमुद्यां नदी संज्ञायाः विकल्पः दर्शितः एवं खलु इत्यभिप्रायेण आदौ नदी संज्ञा विकल्पेन भवति इति लिखितम्। यद्यपि प्रकृतो निषेधः अनेन विकल्प्यते इति प्राञ्चः। यद्यपि प्रकृतो निषेधः इत्युक्ते नेयंगवंग स्थानावस्त्री इति सूत्रेण विधीयमानः निषेधः वामी इति सूत्रेण विकल्प्यते इति प्राञ्चः, तथा च निषेधः न भवति इति सूत्रार्थः। तदानीम् आमि परतः यंगवंगोः स्थानित्वेन दृष्टौ यौ ईदूतौ तयोः नदी संज्ञायाः निषेधः वा भवति इति प्राचीनानान्वये सूत्रार्थः। तथापि निषेधस्य निषेधे विधि विकल्पः फलितो भवति इत्यभिप्रायेण मया तथा सिद्धांत कौमुद्याम् अर्थः कृतः। इदानीं प्रश्नः, यत् यदि प्रकृतः निषेध एव विकल्प्यते वामी इति सूत्रेण, तर्हि तथैव शब्दमर्यादया तथैव अर्थवर्णनं करणीयं खलु। तर्हि निषेधमुखेनैव अर्थः वर्णनीयः, भवद्भिः विधिमुखेन अर्थः किमर्थं वर्ण्यते? तर्हि उच्यते विधिनिषेधयोर्पक्षे विधिपक्षस्वीकारे लाघवं भवति। विधिनिषेधयोः पक्ष उभयोः पक्षे विधिपक्षस्वीकारे लाघवं भवति। कुतः? यदि निषेधः यदि निषेधः एव विधातव्यः भवेत् तर्हि निषेध विधाने प्रतियोगिनः आकांक्षा भवति। अत्र अस्य निषेधस्य प्रतियोगी कः? प्रतियोगी इत्युक्ते निषेध्यः कः इति आकांक्षा भवति। तदा तादृश आकांक्षा उपशमनार्थं निषेध्यस्यापि प्रयोगः करणीयः। यदा विधि विकल्पः उच्यते तदा तु निषेध्यस्य आकांक्षा न भवति। अतः विधि निषेधयोर्पक्षे विधि पक्षे एव लाघवं भवति, न तु निषेध पक्षे। इदम् एकम्। द्वितीयं, निषेध पक्षे अत्र प्राप्तस्य निषेधस्य निषेधः वक्तव्यः खलु। यः प्रकृतः निषेधः प्राप्तः तस्य निषेधस्य विकल्पः वक्तव्यः। तर्हि प्राप्तस्य निषेधस्य विकल्पनार्थम् इदानीं नयर्थस्य कुत्र अन्वयः? नयर्थस्य अन्वयः क्रियायां वक्तव्यः। नयर्थस्य कुत्र अन्वयः? क्रियायां अन्वयः वक्तव्यः। क्रियायाम् अन्वयस्वीकारे इदानीं वैयाकरणानां यः सिद्धान्तः व्यापार मुख्य विशेष्य शाब्दबोधः सः नोपपद्यते। तस्मात् नयर्थाभावस्य धात्वर्थ क्रियायां विशेषणतया अन्वयः स्वीकार्यः। विशेषणतया अन्वय स्वीकारे अयम् अभावः नये प्रसज्य प्रतिषेधार्थको भवति, न तु पर्युदासार्थकः। यतोहि प्रसज्य प्रतिषेधार्थकस्य नयः एव क्रियायाम् अन्वयः अंगीक्रियते। एवं खलु। संबोधनान्तं कृत्वर्थाकारकं प्रथमो बतिः धातु संबंधाधिकार निष्पन्नम असमस्तनय तथा यस्य च भावेन षष्ठीच्येत्युदितद्वयं साधुत्वम् अष्टकस्यास्य क्रियैवावधार्यताम् इति भूषणसारे। अतः असमस्तनयः क्रियायाम् अन्वयः वक्तव्यः। अत्र तु विधित्व पक्षे तु नयः अध्याहारः न करणीयः, तस्य क्रियायाम् अन्वयः न वक्तव्यः इति सर्वं लाघवं वर्तते। एवं खलु। चलन् तथापि निषेध विकल्पे विधि विकल्पः एव फलति। तथा च लाघवात् सह एव सूत्रार्थः उचितः। लाघवात् सह, अत्र लाघवं कीदृशं लाघवं वर्तते इति मूले केवलं लाघवात् स एव सूत्रार्थः, अर्थात् विधिमुखेन प्रवृत्तः यः सूत्रार्थः स एव लाघवात् स्वीकरणीयः।
अत्र निषेध मुखेन सूत्रार्थ स्वीकारे गौरवं किमासीत्, विधि मुखेन सूत्रार्थ स्वीकारे लाघवं किमस्ति इति सम्यक्तया ज्ञातवन्तः खलु, अथवा पुनः मया बोधनीयम्? इदानीं यदि नयर्थ अभाव विशेष्यक शाब्दबोधः एवं अवगम्यताम्, घटः नास्ति, अत्र स्थले घटः नास्ति, घटः नास्ति इत्यनेन घटकर्तृकसत्ताभावः बुध्यते खलु, तर्हि कस्य प्राधान्यमस्ति? घटो नास्ति इत्येतद् वाक्यजन्य अभावस्य। वैयाकरणैः व्यापारमुख्यविशेष्यक शाब्दबोधः अङ्गीक्रियते खलु। घटो नास्ति इत्यस्मात् वाक्यात् तु अभावमुख्यविशेष्यकः शाब्दबोधः जातः, किन्तु वैयाकरणानां सिद्धान्तः वर्तते कर्तृप्रत्यय समभिव्याहार स्थले अर्थात कर्तृवाच्ये व्यापार मुख्य विशेष्यक एव शाब्दबोधः प्राचीनैः नव्यैश्च अंगीक्रियते भूवादयो धातवः इति सूत्रस्थ भाष्य प्रामाण्यात्। अत्र तु नयर्थाभावस्य विशेष्यतया अन्वय स्वीकारे अभाव मुख्य विशेष्यकः शाब्दबोधः जातः, न तु व्यापार मुख्य विशेष्यकः शाब्दबोधः। व्यापार मुख्य विशेष्यक शाब्दबोधोपमा उपादनार्थं नयर्थाभावः प्रतियोगिता संबंधेन व्यापारे विशेषणम् अस्ति इति वक्तव्यम्। एवं खलु? तथा सति अभाव प्रतियोगी घटकर्तृक सत्ता, घटकर्तृक सत्ता भावः अथवा अभाव प्रतियोगी घटकर्तृक सत्ता, उभयोर्मध्ये अर्थे तु भेदः न वर्तते खलु। प्रकार विशेष प्रकारता विशेष्यतयोर्मध्ये भेदः, तात पदार्थे तु भेदः न वर्तते। घट प्रतियोगिक अभावः, अभाव प्रतियोगी घटः, अभाव प्रतियोगी घटः,